ओम श्री गणेशाय नमः। अथ श्री महाविष्णुस्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगद स्वर सत्कृता जय विष्णो रमेशाद्य महापुरुष पूर्वज दैत्यारे काम जनक सर्व काम फलप्रद महावराह गोविंद महायज्ञ स्वरूपक महाविष्णु ध्रुवेशाद्य जगदुत्पत्ति कारण मत्स्यावतारे वेदाना मुद्धाराधार रूपक सत्यव्रतधराधीश मत्स्य रूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृताप्ति करेशान कूर्म रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्तांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्त्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छने भाराक्रान्तां महीं योऽसा उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसा निवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुस्सहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्प उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामे तद्गृहं सुराः उपसर्गा न वेताला न ग्रहा ब्रह्म राक्षसाः न रोगावातिकाः पैत्ताः श्लेष्म संभविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततश्चिरकालस्था भोगः सर्वे सुखादयः संभविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन
स्तोत्रं सर्वार्थसाधकम् एतस्य पठन्नृणां भुक्तिमुक्तिर्न दूरतः देवा भवत्स यद्दुःखं कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरोच्चुरवृषा कपिं हे गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः जय विष्णो रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञस्वरूपक महाविष्णो ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतारे वेदाना मुद्धाराधाररूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृताप्ति करेशान कूर्मरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्त्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छने भाराक्रान्तां महीं योषा उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुस्सहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्प उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामे तद्गृहं सुराः उपसर्गा न वेताला न ग्रहा ब्रह्म राक्षसाः न रोगा वातिकाः पैत्ताः श्लेष्म संभविनस्तथा नाकालमरणं तस्य
कदापि च भविष्यति सन्ततश्चिरकालस्था भोगाः सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठन्नृणां भुक्तिमुक्ति न दूरतः देवा भवत्स यद्दुःखं कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यम् श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरोच्चुरवृषा कपिम् हे गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः जय विष्णो रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविन्द महायज्ञस्वरूपक महाविष्णो ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतारे वेदाना मुद्धाराधाररूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृताप्ति करेशान कूर्मरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्त्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छने भाराक्रान्तां महीं योषा उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुस्सहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्प उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च
नाक्रामे तद्गृहं सुराः उपसर्गा न वेताला न ग्रहा ब्रह्म राक्षसाः न रोगावातिकाः पैत्ताः श्लेष्म संभविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततश्चिरकालस्था भोगः सर्वे सुखादयः संभविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठन्नृणां भुक्तिमुक्तेन दूरतः देवा भवत्स यद्दुःखं कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरोच्चुरवृषा कपिम् ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः जय विष्णो रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञस्वरूपक महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतारे वेदाना मुद्धाराधार रूपक सत्यव्रतधराधीश मत्स्य रूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृताप्ति करेशान कूर्म रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्त्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छने भाराक्रान्तां महीं योऽसा उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसा निवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुस्सहं वृणद्धं च वरं मत्तो देवः परमदुर्लभं
ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्प उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामे तद्गृहं सुराः उपसर्गा न वेताला न ग्रहा ब्रह्म राक्षसाः न रोगा वातिकाः पैत्ताः श्लेष्म संभविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततश्चिरकालस्था भोगाः सर्वे सुखादयः संभविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठन्नृणां भुक्तिमुक्तिः न दूरतः देवा भवत्स यद्दुःखं कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरोच्चुरवृषा कपिं हे गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः जय विष्णो रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकाम फलप्रद महावराह गोविंद महायज्ञस्वरूपक महाविष्णु ध्रुवेशाद्य जगदुत्पत्ति कारण मत्स्यावतारे वेदाना मुद्धाराधार रूपक सत्यव्रतधराधीश मत्स्य रूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृताप्ति करेशान कूर्म रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्तांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्त्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छने भाराक्रान्तां महीं योषा उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसा निवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः
प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुस्सहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्प उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामे तद्गृहं सुराः उपसर्गा न वेताला न ग्रहा ब्रह्म राक्षसाः न रोगा वातिकाः पैत्ताः श्लेष्म संभविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततश्चिरकालस्था भोगः सर्वे सुखादयः संभविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठन्नृणां भुक्तिमुक्ति न दूरतः देवा भवत्स यद्दुःखं कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरोच्चुरवृषा कपिं हे गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः जय विष्णो रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविन्द महायज्ञस्वरूपक महाविष्णो ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतारे वेदानामुद्धाराधाररूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृताप्तिकरेशान कूर्मरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्त्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छने भाराक्रान्तां महीं योषा उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं
स्तुत्वा स्त्रीपीतवाससं प्रणेमुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः स्त्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुस्सहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्प उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामे तद्गृहं सुराः उपसर्गा न वेताला न ग्रहा ब्रह्म राक्षसाः न रोगावातिकाः पैत्ताः श्लेष्म संभविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततश्चिरकालस्था भोगः सर्वे सुखादयः संभविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठन्नृणां भुक्तिमुक्तेन दूरतः देवा भवत्स यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरोच्चुरवृषा कपिम्।